गीता, ज्येष्ठा भगिनी, त्वया साकं मेलके मिलित्वा महदानन्दम् अनुभवामि। मया डिजिटल् डिवाइस् एतेषां यन्त्राणां विषये ज्ञातम्। धन्यवाद रोहन, एषा मम कृते हर्षपूर्णा वार्ता वर्तते। अहं जानामि यत् अन्तर्जालं साम्प्रतिके काले अत्यावश्यकं वर्तते। ममेच्छा वर्तते यत् माम् अन्तर्जालविषये अतिरिक्तशिक्षां शिक्षयितुं समयं प्रददातु। सम्यक्, अहं पश्यामि। अहं श्वः कार्यमुक्तोऽस्मि। श्वः अहं तव गृहम् अवश्यम् आगमिष्यामि। अन्तर्जालविषये च शिक्षयामि। उत्तमम्, एषा त्वया उदारता अस्ति। अवश्यमेव, अहं निजगृहे भवत्याः प्रतीक्षां करिष्यामि। भवतु, श्वः मेलनं भविष्यति। अरे ज्येष्ठा भगिनी, कृपया अन्तः प्रविशतु। अहं बहु हर्षः अनुभवामि यत् भवत्या मम गृहम् आगता। ज्येष्ठा भगिनी, त्वया भणितं यत् अधुना काले सर्वत्र सङ्गणकस्य उपयोगः भवति। एतेन अस्मदीय जीवनमपि अति सरलं सुकरं च जातमस्ति। किं भवती मम अन्तर्जालविषये किमपि अधिकं वक्तुं शक्नोति? अवश्यं राहुल, अहं त्वत्कृते एव अत्र आगता। प्रथमं मम व्यपदिश यत् किमस्ति अन्तर्जालम्। अन्तर्जाल विश्वप्रसृतजालं वर्तते, यम् अशेषजगतः जनाः सङ्गणकेन समं योजयति। अन्तर्जालं विश्वस्य जनाः सञ्चारसूचनानाम् आकलनस्य आदानप्रदानानुमतिः प्रदत्तम्। अन्तर्जालमाध्यमेन भवान् कापि सूचना सन्देशश्च अशेषजगति प्रेषितुं शक्नोति। मम कृते भवती अन्तर्जालस्य अनुप्रयोगाः वदतु। अन्तर्जालस्य विभिन्नक्षेत्रेषु विविधाः उपयोगाः वर्तन्ते। एतेषु सञ्चारप्रकरणेषु अन्तर्जालप्रयोगः, सम्पर्कसाधनप्रकरणे ईमेलद्वारा सन्देशप्रेषणे प्राप्त्यावसरे च भवति। अन्तर्जालं विभिन्नक्षेत्रेषु वृत्तेः उपलब्धाः विषये सूचनाम् अवाप्तुं सहायतां प्रददाति। जनाः आगामिवृत्त्यर्थं स्वसंक्षिप्तजीवनवृत्तान्तम् ऑनलाइन इति साक्षात् प्रेषयितुमपि शक्ष्यन्ति। जगतः सङ्गृहीत पुस्तकानाम् अध्ययनसामग्रीश्च अन्तर्जालमाध्यमेन सरलतया अन्वेष्टुं शक्यन्ते। नूतनविश्वकोशः अपि ऑनलाइन प्रणाल्याः उपरि उपलब्धः वर्तते। अन्तर्जालः अस्मान् स्वास्थ्य औषधक्षेत्रे बहुलाभप्रदाः सूचनाः ददाति। जनाः विभिन्नानां व्याधीनां विषये ज्ञातुं सहायतां च प्राप्तुं शक्ष्यन्ति। अन्तर्जालस्य प्रयोगः पर्यटनस्थलानां विषये सूचना प्राप्तुं सहायी भवति। अस्य उपयोगः अवकाशकाले यात्रा, आवासयानां, रेलयान, वायुयानानाम् आरक्षणे कर्तुमपि शक्यते। ज्येष्ठा भगिनी, वयं निजसङ्गणके अन्तर्जालसुविधा कथं प्राप्तुं शक्नुमः? अन्तर्जाल योजयितुं वयं यन्त्रसम्पृक्तसेवानां सेवा प्रदातॄणाम् आवश्यकता भवति। अन्तर्जालं योजयितुं केचन निर्देशाः वर्तन्ते, यथा डायल अप कनेक्शन, एकीकृत डिजिटल सेवा नेटवर्क, अन्तर्जालस्य साक्षात् उपयोगः, डिजिटल सब्सक्राइबर लाइन, डायल अप कनेक्शन। डायल अप कनेक्शन अन्तर्जाल योजयितुं दूरभाषप्रणाल्याः प्रयोगं करोति। सङ्गणकं मोडम यन्त्रस्य प्रयोगं विदधाति। गृहस्य दूरभाषसम्पृक्तियन्त्रम् एतेन सह योजयति। अन्तर्जालसेवा प्रदाता मोडम इत्यस्य कृते एकं कॉल भविता। लिंक अन्तर्जालस्य उपयोगं कर्तुं सक्षमं भविष्यति। इदम् अन्तर्जालसम्पृक्त्यर्थं प्रथमः उपायः। ISDN डायल-अप कनेक्शन तुल्यं वर्तते, परम् इदं डिजिटल दूरभाषः प्रणाल्याः माध्यमेन सम्पर्कम् उपलब्धं करोति। अन्तर्जाल दूरभाष एकेव समये उपयोगानुमतिः प्रदत्तम्। भवतां कृते एकस्य बाह्य मोडम यन्त्रस्य आवश्यकता भविष्यति।
ISDN सार्वजनिक दूरभाष नेटवर्क प्रणाल्यां व्यापक बैंडविड्थ इत्यस्य डिजिटल सेवा नेटवर्क प्रसारणं समक्षं निर्माति। अर्थोऽस्ति यत् एकमेव समये अधिकं विवरणं प्रेषितुं शक्ष्यन्ति। साक्षात् सम्पृक्तं डायल करणदिशि अन्तर्जाले प्रवेशं कर्तुम् अन्य नेटवर्क प्रणाल्याः आवश्यकता नास्ति। एतत् सदृश प्रस्ताविताः सेवाः स्थायि बैंडविड्थ इत्यस्य उपलब्धता अल्पविलम्बतां सुनिश्चितं करोति। डी अन्तर्जालतः नियोजयितुं भवतां सङ्गणकयन्त्रे 3 आधारभूततत्त्वानाम् आवश्यकता वर्तते। मॉडम अन्तर्जाल सेवा प्रदाता ब्राउज़र। मॉडम एकं यन्त्रमस्ति यं सङ्गणकस्य विवरणप्राप्त्यर्थं प्रेषणानुमतिः प्रदत्तम्। यन्त्रमिदं सङ्गणकसमं सम्पृक्तं भवति। अन्तर्जाल सेवा प्रदाता अथवा ISP एकम् अभिकरणं विद्यते यम् अन्तर्जाल ब्राउज़र एकं सॉफ्टवेयर सेवा यन्त्रमस्ति यं सूचनानां प्रददाति, अन्वेषणं करोति, सञ्चालयति च। प्रसिद्धाः ब्राउज़र सन्ति मोजिल्ला, फायरफॉक्स, गूगल क्रोम, सफारी इति। भवान् अन्तर्जाल नियोजनार्थम् अथवा विद्युत् तार विहीन प्रविध्याः प्रयोगं कर्तुं शक्यन्ते। सङ्गणक यन्त्राणि यानि विद्युत् तार विहीन प्रविध्याः समर्थनं विदधाति तेषु वाईफाई अन्तर्जालं भवति। वाईफाई अन्तर्जालं सङ्गणक नेटवर्क मध्ये विद्युत् तार विना सञ्चारं सक्षमं निर्मीयते। मम केचन मित्राणां पार्श्वे चलदूरभाषयन्त्रे अन्तर्जालसुविधा वर्तते। कोऽपि चलदूरभाषे अन्तर्जालसुविधा कथम् अवाप्तुं शक्यते? चलदूरभाषयन्त्रे अन्तर्जालसुविधां प्राप्तुं निम्नावश्यकताः भवन्ति। चलदूरभाषयन्त्रं यम् अन्तर्जालस्य समर्थनं विदधाति। चलदूरभाषयन्त्रसेवा या विवरणसञ्चरणस्य समर्थनं विदधाति। चलदूरभाषयन्त्रे अन्तर्जालसेवाः प्राप्तुं विवरणसज्जीभूतेन सह चलदूरभाषसेवा प्रदातुः अभिलेख 2G, 3G, 4G एतासु सुविधाः युगान्तरं प्रदर्शयति। अधिकसूचना प्रेषणे प्राप्तकरणस्य च उच्च क्षमतां दर्शयति। विद्युत् तार विना नेटवर्क माध्यमेन उच्च दक्षता प्राप्तकरणस्य क्षमता। 2G नेटवर्क संकीर्ण बैंड नेटवर्क आधारिताः वर्तन्ते। सिग्नल डिजिटल प्रारूपे सञ्चरिताः भवन्ति, ये नाटकवत् कॉल इत्यस्य गुणवत्तां सन्धारयितुं कठिनताम् अपचयम् आनयन्ति। 3G तृतीय युगान्तरस्य चलदूरभाष नेटवर्क लोकप्रियः जातः। एतेन उपकर्तारः चलदूरभाष टैबलेट यन्त्रयोः अन्तर्जालस्य प्रयोगः कर्तुं शक्यन्ते। 3G नेटवर्क प्रणाल्यां विवरण सञ्चरणस्य गतिः 84,300 kbps तः 2 Mbps भवति। 3G नेटवर्क प्रणाल्याम् अधिक विवरण सञ्चरणस्य अनुमतिः प्रदीयते। अतः वॉयस वीडियो कॉल फाइल सञ्चरण अन्तर्जाल सर्फिंग ऑनलाइन टीवी उच्च परिभाषा वीडियो क्रीडितुं सक्षमं विद्यते। 3G उपयोगकर्तॄणां कृते भद्रविकल्पोऽस्ति य सर्वदा अन्तर्जालेन समं सम्पृक्त्यर्थं समुद्यताः वर्तन्ते। 4G चतुर्थ युगान्तरस्य चलदूरभाष नेटवर्क प्रणाल्याः विषये विश्वसिति। असौ भविष्ये बहवः मूल्यवर्धित सेवाः उपलब्धं कारयिष्यति। सर्वाभिः 3G सुविधाभिः सह विवरणम् इदं सञ्चरणम् 1 Gbps तः 100 Mbps मध्ये पूर्णम् अनुमीयते। किं भवते एतत् वक्तुं शक्नोति यत् मम चलदूरभाषयन्त्रे अन्तर्जालं कथं प्राप्स्यते? अवश्यं रोहन, अहं वदामि यत् कीपैड चलदूरभाषयन्त्रे एंड्रॉइड चलदूरभाषयन्त्रे च अन्तर्जालं कथं प्राप्स्यति। सावधानतया निम्नपदानाम् अनुसरणं कुर्यात्। कीपैड आधारित चलदूरभाषयन्त्रेषु अन्तर्जालस्य प्रयोगः एवं विधा। प्रथमं मेनु इत्यस्य चयनं कुरु।
तदा अन्तर्जालस्य अधुना होम् पृष्ठम् उद्घाटनं होम् इत्यस्य अथवा होम् स्क्रीन् इत्यस्य उपरि 0 नुदतु। अग्रे वेब् सूचना पञ्जीकरणार्थं गो टु एड्रेस् अन्वेष्य सूचना पञ्जीकृत्वा उचितं पिञ्जं चिनुत। तदा वेब् अन्वेषणार्थं गवेषणशब्दं पञ्जीकृत्वा गवेषणं शब्दं चिनुत। सेवातः सम्पृक्तार्थं भवान् ब्राउजिंग् इति प्रारब्धं कर्तुं शक्यते। वाइफाई सेटिंग इति द्रष्टुं सेटिंग इत्यत्र गच्छतु। सेटिंग व कनेक्टिविटी इति पिञ्जः चिनुत। इत्येतयोः चयनं कुरु। तदा यः सम्पृक्तिः भवान् इच्छति तस्य चयनं कुरु। यदि आवश्यकता भवेत् तदा पास्वर्ड एंड्रॉयड चलदूरभाषयन्त्रेषु अन्तर्जालं योजयितुं सर्वप्रथमं एंड्रॉयड सौविध्ययुते चलदूरभाषयन्त्रे टैबलेट इत्यस्य सेटिंग इत्यत्र गच्छतु। एषः ऐप् इति सूचनाद्वारा सेटिंग आइकन कदापि नोटिफिकेशन बार द्वारापि कर्तुं शक्यते। अधुना सेटिंग्स मेनु विवरणे विद्युत्तारविहीन नेटवर्क सेटिंग्स अन्वेषणं कुरु। अधिकेषु यन्त्रेषु अधिक सेटिंग्स पिञ्जं चिनुत। अधुना यदि भवान् विद्युत्तारविहीन नेटवर्क सेटिंग्स प्रणाल्यां प्राप्ताः तर्हि द्वयोः विधयोः योजयितुं कर्तुं शक्यते। चलदूरभाष अन्तर्जालं वाइफाई चलदूरभाषतः अन्तर्जालं नियोजयितुं नोटिफिकेशन इति विवरणम् अद्य कर्ष्यन्त्या चलदूरभाष विवरण विकल्पे चिनुत अथवा तदनन्तरं मोबाइल नेटवर्क पिञ्जः नुदतु। यत्र मोबाइल डाटा चेक बॉक्स इत्यत्र नुदतु। यदा भवान् तत्र नोदयति तदा भवतः चलदूरभाषयन्त्रे अन्तर्जालसमं नियोजिते भविष्यति। एंड्रॉयड चलदूरभाषेष्वपि वाइफाई इत्यस्य सुविधा उपलब्धा अस्ति। तर्हि ज्येष्ठा भगिनी तं केन प्रकारेण योजयिष्यन्ति? बहु सरलतया अहं त्वां पश्यामि यत् केन प्रकारेण त्वं वाइफाई सेवाभिः नियोक्ष्यतु। सर्वप्रथमं नोटिफिकेशन मेनु इत्यत्र उपलब्ध चलदूरभाष वाइफाई विकल्पं चिनुत। अधुना तत्र उपलब्धानां अन्तर्जाल नेटवर्क सुविधानां सूची प्रदर्शिता। यदि भवान् पार्श्वे वाइफाई नेटवर्क इत्यस्य विकल्पो अस्ति तर्हि स्वतः एव नेटवर्क समं योजितो भविष्यति। यदि पासवर्ड इत्यस्य आवश्यकता भवेत् तर्हि तं पञ्जीकृत्वा कनेक्ट इत्यत्र नुदतु। चलदूरभाष ब्रॉडबैंड प्रविधि यः वायरलेस वाइड एरिया नेटवर्कं नाम्ना अपि अभिज्ञाता सः चलदूरभाष अन्तर्जालस्य सुविधा प्रददाति। चलदूरभाष ब्रॉडबैंड इत्यस्य प्रयोगं कर्तुं भवान् विवरणपत्रस्य विवरण योजनया समं चलदूरभाष ब्रॉडबैंड सुविधा प्रदातुः आवश्यकता भवति। भवान् निजोपकरणे विवरण योजना प्राप्य सब्स्क्राइबर सिम इत्यस्य कृते चलदूरभाष ब्रॉडबैंड सुविधार्थं सुनिश्चितं कुर्यात्। चलदूरभाष प्रचालकः उपकरणं च विक्रेता प्रदास्यति। प्रथमवारं ब्रॉडबैंडं सुविधां नियोजितार्थं निम्नपदानि अनुसरेयुः। नोटिफिकेशन एरिया इत्यत्र नेटवर्क आइकन स्थले नोदयित्वा नेटवर्कतः नियोजनार्थं विकल्पम् उद्घाट्य स्वचलदूरभाषयन्त्रस्य ब्रॉडबैंड इत्यत्र दक्षिणनोदनं कृत्वा कनेक्ट इति नुदतु। यदि वदेत् तर्हि एक्सेस पॉइंट नाम अथवा एक्सेस स्ट्रिंग उपयोगकर्तुं नाम पासवर्ड इति टङ्कय। यदि भवान् केनापि ऑटो कनेक्ट सेटिंग इत्यमुं परिवर्तितुम् इच्छति तर्हि तं परिवर्तयेत्। तदा प्रवर्तितम् इत्यत्र नुदतु। ब्रॉडबैंड प्रणाल्याः उपयोगं कृत्वा अन्तर्जालं नियोक्तुं नोटिफिकेशन क्षेत्रे नेटवर्क इति प्रणाल्याः आइकन इति चिह्ने नोदयित्वा नेटवर्क सम्पृक्तार्थं विकल्पम् उद्घाटयतु। स्वकीय चलदूरभाषयन्त्रे ब्रॉडबैंड नामोपरि नुदतु। तदा कनेक्ट इति पिञ्जः नुदतु। यदि आवश्यकं भवेत् तर्हि स्वचलदूरभाषस्य ब्रॉडबैंड पिन इति अङ्कान् नोदयित्वा
ब्रॉडबैंड प्रणाल्याः प्रयोगं कृत्वा अन्तर्जालम् इंटर इति पिञ्जः नुदतु। नोटिफिकेशन क्षेत्रे नेटवर्क आइकन पिञ्जोपरि नोदयित्वा नेटवर्क नियोजनार्थं विकल्पम् उद्घाटय। स्वचलदूरभाषयन्त्रे ब्रॉडबैंड नामोपरि नुदतु, तदा डिस्कनेक्ट इति पिञ्जः नुदतु। मया श्रुतं यत् कोऽपि स्मार्ट चलदूरभाषयन्त्रं लैपटॉप समं संयोजयितुं कर्तुं शक्यते। किमेतत् सत्यं, ज्येष्ठा भगिनी? आम्, सत्यम्। त्वं स्मार्ट चलदूरभाषयन्त्रं लैपटॉप साकं सम्पृक्तं कर्तुं शक्यते। स्मार्टफोन, लैपटॉप एतयोः यन्त्रयोः योजयितुं भवतः स्मार्टफोन स्वतः वाईफाई हॉटस्पॉट सुविधायां परिवर्तितं जातम्, यः लैपटॉप एक्सेस इति कर्तुं शक्यते। एंड्रॉइड फोन अथवा टैबलेट यन्त्रयोः लैपटॉप सह नियोक्तुं निम्नपदानि अनुसरेत्। प्रथमम् इति विवरणं प्रति गच्छ। केषुचित् दूरभाषेषु निर्मातुम् एप्स् इत्यत्र एप् इति सुविधाः भवन्ति। अधुना सम्पृक्त वहनीय हॉटस्पॉट एतत् सदृश किमपि विकल्पं नुदतु। अग्रे वहनीय हॉटस्पॉट सदृश एतत् सदृश कस्यापि विकल्पं चालय। नेटवर्क इत्यस्य नाम स्थापय अथवा पासवर्ड इति संख्याः स्थाप्य तदा दक्षिणे करे अधः प्रदत्त वायरलेस नेटवर्क माध्यमेन समं लैपटॉप नेटवर्कं नियोजय। अन्तर्जाल सम्बद्ध शिक्षणं रुचिकरं नासीत्। अधुना वयं रुच्योत्पादक गतिविध्यां भागं ग्रहीष्यामः। ज्येष्ठा भगिनी, किं त्वया ज्ञातं यत् अन्तर्जाले किमपि अन्वेषणसमये हाइपर लिंक इत्यत्र समक्षं www किमर्थं लिख्यते? www इत्यस्य अर्थोऽस्ति वर्ल्ड वाइड वेब इति। वर्ल्ड वाइड वेब एतत् सन्दर्भे मया बहु श्रुतम्। किं भवती किमपि विषयेऽस्मिन् वक्तुं शक्नोति? अवश्यं रोहन, अहं वर्ल्ड वाइड वेब विषये वदामि। www वर्ल्ड वाइड वेब एकः प्रतीकः वर्तते। वेब उपसमुच्चयः वर्तते, पर्यायः नास्ति। वेब पृष्ठात् निष्पन्नं वर्तते, यस्य वेब ब्राउजर इत्यस्य उपयोगं कृत्वा तत्र प्राप्यते। टेलनेट, एफटीपी, अन्तर्जालीय क्रीडा, अन्तर्जाल रिले सम्भाषणम्, ईमेल इति एताः अन्तर्जालस्य प्रभागाः वर्तन्ते, न तु विश्वव्यापी वेब पटलस्य। एतानि अन्तर्जालस्य अङ्कानि वर्तन्ते। एकः विधिः अस्ति यस्य प्रयोगः वेब पृष्ठान् भवतः सङ्गणके स्थान अन्तर्जालं क्रियते। हाइपर टेक्स्ट समं शब्दवाक्यांशः अपरा वेबसाइट सह सम्पर्कं निर्मीयते। वर्ल्ड वाइड वेब इत्यस्य अङ्गाः वर्तन्ते वेब सर्वर, वेब ब्राउजर, वेब पेज, वेबसाइट, वेब एड्रेस एते। वेब सर्वर एका पद्धतिः वर्तते या अन्तर्जाले उपयोगकर्तां विषयवस्तु सेवाः च उपलब्धाः वर्तन्ते। वेब सर्वर्स् एतानि सङ्गणकानि सन्ति ये वेब पृष्ठाः उपलभ्यते। प्रत्येकस्य वेब सर्वर इत्यस्य एक IP सूचना डोमेन नामतः भवति। उदाहरणार्थं यदि भवान् ब्राउजर इत्यत्र पञ्जीकारितं तर्हि इति वेब सर्वर यस्य डोमेन द्वारा google.com इत्यमुं प्रति निवेदनं प्रेषयति। वेब पटलस्य पृष्ठानि स्वीय ब्राउजर इत्यमुं प्रति प्रेषणे साहाय्यं भवति। वेब ब्राउजर एकः सॉफ्टवेयर अनुप्रयोगः यस्य प्रयोगः वर्ल्ड वाइड वेब प्रणाल्यां गवेषण पुनः प्राप्त्यर्थं विषय सूचनां प्रदर्शने भवति। एतद् अतिरिच्य छायांकानि अन्य विवरणानि प्राप्त्यर्थं यथा ग्राहकः सेवा मॉडल सङ्गणके वेब ब्राउजर एकः ग्राहक सेवा वर्तते यः वेब सर्वरतः सम्पर्कं कृत्वा वेब सर्वर सूचनाः वेब ब्राउजरं प्रति पुनः प्रेषयति, यः परिणामान् सङ्गणके दर्शयति। ब्राउजर इत्यमुं साहाय्यं प्रददाति। वेब पृष्ठेभ्यः
वर्ल्ड वाइड वेब निर्मीयन्ते। एतत् विवरणं भाषायां लिख्यन्ते, भवतः ब्राउज़र् माध्यमेन अनुवादितं क्रियते। वेब पृष्ठानि स्थिरं गतिशीलानि च भवन्ति। स्थिरपृष्ठं प्रत्येकवारम् उद्घाटनावसरे एकमेव विषयवस्तुः प्रदर्शयति। गतिकं पृष्ठ प्रत्येकवारं पृथक् पृथक् विषयवस्तुः प्रदर्शयति। एतानि पृष्ठानि आदर्शरूपिण्यां भाषायां यथा PHP, पर्ल, ASP अथवा JSP रूपेण लिख्यन्ते। परस्परसम्बद्धपृष्ठानां सङ्कलनं विद्यते। सामान्यतया एते पारस्परिकरीत्या बहुसाम्यसन्धारणविषयेषु आधारिताः वर्तन्ते। वेबसाइट उद्घाटनानन्तरं प्रथमपृष्ठं होम पृष्ठरूपेण ज्ञायते। वेब सूचना एषा पङ्क्तिः एड्रेस, प्रोटोकॉल, डोमेन नेम, फाइल इति वर्तन्ते। सामान्यतया अन्तर्जाले एतस्य प्रयोगः वेब पृष्ठचित्र अन्य विवरणानां सूचनोल्लेखनार्थं क्रियते। वेब ब्राउज़र् उपयोगी अनुप्रयोगः वर्तते, यः वर्ल्ड वाइड वेब सूचनानाम् अन्वेष्टुं निर्मिताः। सामान्य पक्षाणि ब्राउज़र् पक्षतः संलग्नानि भवन्ति। डाउनलोड बुकमार्क पासवर्ड इत्यस्य लक्षणानि वर्तन्ते। अत्र क्रियाः यथा सर्च इंजन, टूल बार, टैब्ड ब्राउजिंग, एडवर्टाइजमेंट, फिल्टरिंग, HTML, एक्सेस बटन, पॉप-अप, ब्लॉकिंग इति भवन्ति। अधुना वयं विभिन्नप्रकारकाः वेब ब्राउज़र् विषये जानीमः। वेब ब्राउज़र् पटलस्य विभिन्नाः पक्षाः। इंटरनेट एक्सप्लोरर, फायरफॉक्स, क्रोम, ओपेरा, सफारी एते वर्तन्ते। इंटरनेट एक्सप्लोरर माइक्रोसॉफ्ट द्वारा सज्जीभूतः माइक्रोसॉफ्ट विंडोज इत्यस्य ऑपरेटिंग सिस्टम इत्यस्य सहायक सामग्री रूपेण 95-90 वर्षे आनीतः। इदं वैश्विकस्तरे सर्वाधिकम् उपयोगी ब्राउज़र् यन्त्रं वर्तते। ब्राउज़र् यन्त्रम् ऑनलाइन सञ्चालने भद्रकार्याचरणार्थं गतिकसंरक्षा प्रविध्यार्थम् अपि उपयोगी सिद्धमस्ति। फायरफॉक्स मोजिल्ला इत्यतः प्राप्तं ब्राउज़र् प्रणाली वर्तते, अथ च इंटरनेट द्वितीया प्रसिद्धा ब्राउज़र् प्रणाली वर्तते। किं भवती स्वसङ्गणके फायरफॉक्स इत्यस्य प्रयोगः नैव करोति? आम्, एतस्य प्रयोगः अहं सङ्गणकयन्त्रे करोमि। गूगल क्रोम द्वारा विकसिता एका प्रणाली वर्तते। अतिसूक्ष्माकृतिं परिष्कृत्य प्रविध्यासमं नियोजयति, येन वेब तीक्ष्णा, सुकरः, सुरक्षितः च जायते। ओपेरा सॉफ्टवेयर प्रणालया 96-90 वर्षे ओपेरा ब्राउज़र् इत्यस्य विकासः कृतः। ओपेरा अन्येभ्यः ब्राउज़र् प्रणालीभ्यः तीव्रकार्यम् आचरति। कीबोर्ड, विंडोज, जूम फंक्शन एतैः सह सरलतया प्रचलति। एषा जावा विहीन रूपद्वयं प्राप्यते। अन्तर्जाले आगतानां नूतनजनानां कृते आदर्श ब्राउज़र् प्रणाली वर्तते। सफारी ब्राउज़र् एप्पल INC द्वारा विकसिता जाता, अपि च मैक OS X इत्यत्र सम्मिलिता वर्तते। एषा सर्वप्रथमं जनवरी मासस्य 2003 वर्षे पब्लिक बीटा नाम्ना प्रारब्धा। एषा वेब ब्राउज़र् प्रणाली सर्वासु नवीनतमायाः प्रविध्याः यथा XHTML, CSS2 इत्यादयः समर्थनं विदधाति। ज्येष्ठा भगिनी, अधुना मम वेब ब्राउज़र् कथम् उद्घाटय इति प्रदर्शय। सम्यक्, वेब ब्राउज़र् उद्घाटनार्थं निम्नपदानि अनुसरेत्। स्टार्ट् इति पिञ्जः नुदतु। टोटल प्रोग्राम इत्योपरि गत्वा कस्यापि प्रणाल्यां नुदतु। ब्राउजिंग विंडो दृष्टिपथम् आयास्यति। सामान्यतया निम्नरीत्या विभक्ताः भवन्ति।
वेब ब्राउजर निम्नतयाः विभक्ताः सन्ति। टाइटल बार, वेब पेज, वेब ब्राउजर वा एतस्याः नाम प्रदर्शयति। मिनिमाइज, रिस्टोर पिञ्जः पिधानं वा एड्रेस बार स्थले वेबसाइट नाम URL यस्य अन्वेषणं भवान् क्रियते तत् लिखतु। एतेषु गो, रिफ्रेश वा स्टॉप एताः पिञ्जाः भवन्ति। गो इति पिञ्जः वेब पृष्ठम् अथवा वेबसाइट इति पृष्ठं दृश्यमानार्थं सहायतां करोति। रिफ्रेश इति पिञ्जः वेब पृष्ठं पुनरुद्घाटने सहायतां करोति। स्टॉप इति पिञ्जः एक्सप्लोरर इति प्रणालीद्वारा प्रवर्त्यमानं केनापि अनुप्रयोगम् अवरोधने सहायतां करोति। एड्रेस बार इत्यस्य वामदिशि बैक वा फॉरवर्ड एतौ पिञ्जौ भवतः। एते पिञ्जाः भवताम् अधुनावधौ प्रचल्यमानायाः अग्रिमपृष्ठे च गन्तुं सहायतां करोति। मेन्यू बार इत्यत्र बहवः विकल्पाः भवन्ति, यथा फाइल, एडिट, व्यू, फेवरेट, टूल्स, हेल्प इत्यादयः। वेब पृष्ठं यं पृष्ठं विद्यते यत्र वेबसाइट अथवा वेब पृष्ठं स्टेटस इति दृश्यन्ते। स्टेटस बार वेबसाइट वेब पृष्ठस्य प्रगतिः स्थितिं विषये वंटिंग, लोडिंग, डन दर्शयित्वा सूच्यते। सर्च इंजन एते सदृशाः वेबसाइट सुविधाः वर्तन्ते येषाम् उद्देश्यः तं वेबसाइट इति सुविधाम् अन्विष्य सूचनां प्राप्तुम् अन्विष्यते, परं तस्य पार्श्वे वेबसाइट इत्यस्य विशिष्ट विवरणं नास्ति। केचन प्रसिद्धाः सर्च इंजन यथा गूगल, याहू, MSN विद्यन्ते। गूगल सर्वेषु प्रसिद्ध सर्च इंजनेषु अन्यतमः। SE वेब सर्फ कर्तुं येषां वैद्युत यन्त्राणां प्रयोगं कुर्वन्ति ते रोबोट स्पाइडर नाम्ना विख्याताः सन्ति। www इत्यनेन सह याचितसूचनाम् अन्वेष्टुम् अन्तर्जाले 4 स्थानेषु भ्रमन्ति। मल्टी मेटा SE इत्यस्य अर्थः भवतां कीवर्ड अन्वेषणक्रमे एकतोऽधिक SE योजिताः सन्ति। SE गूगल, बिंग एतस्य उदाहरणे स्तः। निर्देशिका वेबसाइट इत्यस्य विवरणिकायाः उपयोगं करोति, या हि हस्तैः समीक्षिता तासु उपलब्धसूचनानुसारि विभक्ता जाता। याहू विवरणिका SE इत्यस्य उदाहरणं वर्तते। सर्च इंजन अन्तर्जाले सूचना अन्वेष्टुं यन्त्राणि सन्ति। सर्च इंजन वेब पृष्ठ सदृश भवन्ति, तानपि वेब ब्राउजर प्रयोगं कृत्वा उद्घाटनावश्यकता भवति। साधारणतया सर्च इंजन शब्दानां समूह विषये आधारिता वर्तते। एताः शब्दाः जनोक्तयः वा कीवर्ड नाम्ना अभिज्ञाताः। अन्वेषणस्य परिणामाः वेब पृष्ठानां भवितुं शक्नोति, चित्राणां, सूचनानां, अन्य प्रकाराणां विवरणानां भवितुं शक्नोति। एतेषां सर्च इंजन ज्येष्ठा भगिनी, वयम् अन्तर्जाले कस्यापि सूचनाम् अन्वेष्टुं सर्च इंजन इत्यस्य प्रयोगं केन प्रकारेण कुर्वन्तु। गूगल इति सर्वाधिकं प्रयुक्तं सर्च इंजन वर्तते, यस्य प्रयोगं कुर्वन् कस्यापि सूचना अन्वेष्टुं निम्न पदानि अनुसरन्तु। प्रथमं वेब ब्राउजर प्रारभतु अथवा चालयतु। तदा एड्रेस बार, लोकेशन बार इति टङ्कयतु, यथा www.google.com.in इति। अनुमानं कुरु यत् यदि भवान् ग्रामीणभारते विद्यालयानां सूचनां प्राप्तुमिच्छति तर्हि स्कूल्स इन रूरल इंडिया इति कीवर्ड पिञ्जः नुदतु। अधुना अन्वेष्टुं सर्च इति पिञ्जः नुदतु, अथ च इंटर पिञ्जः नुदतु। दृष्टानां सर्वेषां लिंक पृष्ठानां सूची दर्शनीया, यैः समं प्रत्येकस्य वेबसाइट इत्यस्य संक्षिप्त विवरणम् अपि द्रक्ष्यति। उपयुक्त लिंक नुदतु।
यदि त्वं केनापि अन्यविषये सूचनाम् अवाप्तुम् इच्छति तर्हि सर्च इंजन इत्यस्य होम पृष्ठोपरि गन्तुं बैक इति पिञ्जः नुदतु। अधुना यापि सूचना भवान् इच्छति तस्य कीवर्ड इति पिञ्जः नुदतु। तदा सर्च पिञ्जः नुदतु। विभिन्नानां वेबसाइट पृष्ठानां लिंक इति सूचनाः आगमिष्यन्ति। उपयुक्त लिंक सूचना चिनोतु। वाञ्छिताः सूचनाः पठन्तु। यदि त्वं कोऽपि लिंक इति सुविधा रुच्यते अथ च तस्य लिंक इति विषयोपरि पुनः गन्तुम् इच्छति तर्हि तं पृष्ठं बुकमार्क इति संकेतं निर्मातुं शक्यते। तदा ब्राउजिंग विंडोतः बहिरागन्तुं भवान् दक्षिणहस्तोपरि क्लोज इति पिञ्जः नुदतु। अधुना रोहन, अहम् इच्छामि यत् सर्च इंजन इत्यस्य प्रयोगः भवान् स्वयं कुरु। सत्यम्, केवलम् इदं वक्तव्यं यत् किम् अन्वेष्टव्यम्। सम्यगस्ति। गूगल इति अन्तर्जालसुविधायाः प्रयोगं कृत्वा ग्रामीणभारते संगणकशिक्षाम् अन्वेष्य। प्रथमः चरणः, वेब ब्राउजरम् उद्घाटय। एड्रेस बार स्थले www.google.com इति टङ्कय। अन्वेषण बॉक्स इति स्थले कंप्यूटर लिटरेसी इन रूरल इंडिया इति टङ्कय। गूगल सर्च इति नोदय। बहवः परिणामाः संगणकपृष्ठेऽस्मिन् प्रस्तुताः। अधुना त्वयम् अन्तर्जालविषये बहु ज्ञातम्। चल साम्प्रतं रुच्युत्पादिकायां गतिविध्यां भागं गृहामः।